श्री मां ब्रह्मचारिणी देव्यै नमः। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखरां जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभां गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्रां धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीं तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखरां जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभां गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्रां धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीं तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखरां जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभां गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्रां धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधरां कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीं तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी
प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी
प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीयदुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीयदुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीयदुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनीं धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी
प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्म चारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रर्घकृतशेखराम् जपमाला कमण्डलुधरा ब्रह्मचारिणी शुभाम् गौरवर्णा स्वाधिष्ठान् अस्तितां द्वितीय दुर्गा त्रिनेत्राम् धवलपरिधानां ब्रह्मरूपां पुष्पालङ्कारभूषिताम् पद्मवन्दना पल्लवाराधरा कातं कपोलां पीनपयोधराम् कमनीयां लावण्यां स्मरेर्मुखे निम्ननाभिनितम्बनीम् तपश्चारिणी त्वं हिताय पत्रय निवारिणीं ब्रह्मरूपधरा ब्रह्म चारिणी प्रणमाम्यहम्। नवचक्रभेदनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदा सुखदा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदा मानदा ब्रह्मचारिणी प्रणमाम्यहम्।